అందరికీ నమస్కారం భక్తి సంగీతానికి స్వాగతం నా పేరు శారదా కామేశ్వరి శ్రీ మీనాక్షి పంచరత్నం సహస్ర సహస్రకోటి సదృశాం కేయూరహారోజ్వలాం బింబోష్ఠీ స్మిత దంత పంక్తిరుచిరా పీతాంబరాలంకృతాం विष्णुब्रह्मसुरेन्द्रसेवितपदां तत्त्वस्वरूपां सेवां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् मुक्ताहारलसत्किरीटरुचिरां पूर्णेन्दुवक्त्रप्रभां सिञ्जन्नूपुरकिङ्किणीमणिधरां पद्मप्रभासुरां सर्वाभीष्टफलप्रदां गिरिसुतां वाणीरमासेवितां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् श्रीविद्यां शिव वामभागनिलयां ह्रीङ्कारमन्त्रोज्ज्वलां श्रीचक्राङ्कितबिन्दुमध्यवसतिं श्रीमत्सभानायिकां श्रीमत्षण्मुखविघ्नराजजननीं श्रीमज्जगन्मोहिनीं मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिम् श्रीमस्सुंदरनायिका भयहरां ज्ञानप्रद निर्मला श्याम कमलासनार्चित पद नारायण सू वीणा वेणुमदवाजरसिका अंबि मीनाक्षी प्रणतस्म सततमहु्यारा निधि नानायोगिमुनीन्द्रहृत्स वसतिं नानार्धसिद्धिप्रदां नानापुष्पविराजिताङ्ग्रियुगलां नारायणेनार्चितां नादब्रह्ममयीं परात्परतरां नानार्धतत्त्वात्मिकाम् मीनाक्षीम प्रणतोस्मि सततमहं करुण्यवाराम् निधिम् मीनाक्षीम प्रणतोस्मि सततमहं करुण्यवाराम् निधिम् मीनाक्षीम प्रणतोस्मि सततमहं करुण्यवाराम् निधिम् इति श्री स्मत् शंकराचार्य कृतम् मीनाक्षी पंचरत्नं सम्पूर्णम् शुभम्